दशमस्कन्धः अथ चत्वारिंशोऽध्यायः फ्रॉम श्लोका 16 यानि यानि रूपाणि क्रीडनार्थं बिभर्षिः तैरामृष्टशुचो लोका यदा गायन्ति ते यशः कारणमत्स्याय प्रलयाब्धिचराय च अयशीष्णे नमस्तुभ्यम् मधुकैटभमृत्यवे अगोपाराय बृहते नमो मन्दरधारिणे इत्युद्धार विहाराय नमः सूकरमूर्तये नमस्ते अद्भुत सिंहाय साधु लोक भयापः वामनाय नमस्तुभ्यम् क्रान्तत्रिभुवनाय च नमस्ते अद्भुत सिंहाय साधु लोक भयापः वामनाय नमस्तुभ्यम् क्रान्तत्रिभुवनाय च नमो भृगूणां पतये नक्षत्रवनच्छिदे नमस्ते रघुवर्याय रावणान्तकराय च नमो भृगूणां पतये धृतक्षत्रवनच्छिदे नमस्ते रघुवर्याय रावणान्तकराय च नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय अनिरुद्धाय सात्वता पतये नमः नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय अनिरुद्धाय सात्वतां पतये नमः नमो बुद्धाय शुद्धाय दैत्यदानवमोहिने दैत्यदानवमोहिने
प्रेच्छप्राय क्षत्रहन्त्रे प्रेच्छप्राय क्षत्रहन्त्रे प्रेच्छप्राय क्षत्रहन्त्रे नमस्ते कल्किरूपिणे नमस्ते कल्किरूपिणे नमस्ते कल्किरूपिणे नमो बुद्धाय शुद्धाय दैत्यदानवमोहिने प्रेच्छप्राय क्षत्रहन्त्रे नमस्ते कल्किरूपिणे भगवन् जीवलोकोऽयम् भगवन् जीवलोकोऽयम् भगवन् जीवलोकोऽयम् मोहितः तव मायया मोहितः तव मायया मोहितः तव मायया अहं ममेति असद्ग्राहो अहममेति असद्ग्राहो अहममेति असद्ग्राहो भ्राम्यते कर्मवर्त्मसु भ्राम्यते कर्मवर्त्मसु भ्राम्यते कर्मवर्त्मसु भगवन् जीवलोकोऽयम् मोहितः तव मायया अहममेति असद्ग्राहो भ्राम्यते कर्मवर्त्मसु अहं च आत्मात्मजागार अहं च आत्मात्मजागार अहं च आत्मात्मजागार तारार्थस्वजनादिषु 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 भ्रमामि स्वप्नकल्पेषु भ्रमामि स्वप्नकल्पेषु भ्रमामि स्वप्नकल्पेषु मूढः सत्यधिया विभो मूढस्तत्यधिया विभो मूढस्तत्यधिया विभो अहं च आत्मात्मजागार तारार्थस्वजनादिषु भ्रमामि स्वप्नकल्पेषु मूढस्तत्यधिया विभो अनित्यानात्मदुःखेषु नित्यानात्मदुःखेषु अनित्यानात्मदुःखेषु विपर्ययमतिर्ह्यहम् विपर्ययमतिर्ह्यहम् द्वन्द्वारामस्तमोविष्टः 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 न जाने त्वा आत्मनः प्रियम् जानेत्वा आत्मनः प्रियम् न जानेत्वा आत्मनः प्रियम् अनित्यानात्मदुःखेषु विपर्ययमतिर्ह्यहम् द्वन्द्वारामस्तमोविष्टः न जानेत्वा आत्मनः प्रियम् यदा बुधो जलं हित्वा यथा बुधो जलं हित्वा यथा बुधो जलं हित्वा प्रतिच्छन्नं तदुद्भवैः प्रतिच्छन्नं तदुद्भवैः प्रतिच्छन्नं तदुद्भवैः अभ्येति मृगतृष्णां वै अभ्येति मृगतृष्णां वै अभ्येति मृगतृष्णां वै तद्वत्त्वाहं पराङ्मुखः तद्वत्त्वाहं पराङ्मुखः तद्वत्त्वाहं पराङ्मुखः यथा बुधो जलं हित्वा प्रतिच्छन्नं तदुद्भवैः अभ्येति मृगतृष्णां वै तद्वत्त्वाहं पराङ्मुखः मोक्षयेऽहं कृपणधीः मोक्षयेऽहं कृपणधीः मोक्षयेऽहं कृपणधीः कामकर्महतं मनः कामकर्महतं मनः कामकर्महतं मनः ओदुं प्रमातिभिश्चाक्षैः योद्धुं प्रमादिभिश्चाक्षैः योद्धुं प्रमादिभिश्चाक्षैः क्रियमाणमितस्ततः यमानमितस्ततः यमानमितस्ततः मोक्षयेऽहं कृपणधीः कामकर्महतं मनः योद्धुं प्रमादिभिश्चाक्षैः क्रियमाणमितस्ततः सोऽहं तवाङ्ग्युपगतोऽस्मि सोऽहं तवाङ्ग्युपगतोऽस्मि असतां दुरापम् सोऽहं तवाङ्घ्रिपगतोऽस्मि सतां दुरापम् सोऽहं तवाङ्घ्रिपगतोऽस्मि सतां दुरापम् तच्चाप्यहं भवदनुग्रह ईश मन्ये तच्चाप्यहं भवदनुग्रह ईश मन्ये तच्चाप्यहं भवदनुग्रह ईश मन्ये हिंसो भवेद्यर्हि संसरणापवर्गः
पुंसो भवेद्यर्हि संसरणापवर्गः पुंसो भवेद्यर्हि संसरणापवर्गः त्रय्यब्जनाभसदुपासनया मतिः स्यात् जनाभसदुपासनया मतिः स्यात् त्रय्यब्जनाभसदुपासनया मतिः स्यात् अहं तवाङ्घ्रिपगतोऽस्मि सतां दुरापम् तच्चाप्यहं भवदनुग्रह ईश मन्ये पुंसो भवेद्यर्हि संसरणापवर्गः त्रय्यब्जनाभसदुपासनया मतिः स्यात् नमो विज्ञानमात्राय नमो विज्ञानमात्राय सर्वप्रत्ययहेतवे सर्वप्रत्ययहेतवे विशेषप्रधानाय पुरुषेशप्रधानाय ब्रह्मणे अनन्तशक्तये ब्रह्मणे अनन्तशक्तये नमो विज्ञानमात्राय सर्वप्रत्ययहेतवे पुरुषेशप्रधानाय ब्रह्मणे अनन्तशक्तये नमस्ते वासुदेवाय नमस्ते वासुदेवाय सर्वभूतक्षयाय च सर्वभूतक्षयाय च श्रीकेश नमस्तुभ्यम् ऋषिकेश नमस्तुभ्यम् प्रपन्नं पाहि मां प्रभो प्रपन्नं पाहि मां प्रभो नमस्ते वासुदेवाय सर्वभूतक्षयाय च ऋषिकेश नमस्तुभ्यम् प्रपन्नं पाहि मां प्रभो श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरस्तुतिर्नाम चत्वारिंशोऽध्यायः श्रीमद्भागवते